श्रीमद् वाल्मीकि रामायणम् अरण्यकाण्डम् इतः परं प्रक्षिप्तोऽयं सर्गो दृश्यते। ब्रह्मनादिष्टो वासवः सह निद्रया लङ्कामेत्य तया राक्षसान् प्रमोहयन् सीतान्तिकं प्राप्य रामकुशलनिवेदनाश्वासयन् स्ववासवत् प्रत्यायनार्थ चाम्लान कुसुमत्वादीनि अनन्य लिंगानि दर्शयित्वा क्षुत्तु धरण हविः प्राय पार्य पार्पयन् सा रामलक्ष्मणाभ्यां निवेदितं तत् पायसं पीत्वा क्षुद्यादि दुःखं जहौ। प्रविशितायां सीतायां लंकां प्रतिपितामहः। तदा प्रोवाच देवेन्द्रं परितुष्टं शतक्रतुं त्रैलोक्यस्य हिताय रक्षसामहिताय च लंकां प्रवेशिता सीता रावणेन दुरात्मना पतिव्रता महाभागा नित्यं चैव सुखेदिता। अपश्यन्ती च भर्तारं पश्यन्ती राक्षसी जनं राक्षसीभिः परिवृता भर्तुर्दर्शनलालसा निविष्टा हि पुरी लंका गिरिनदनदीपतेः। कथं ज्ञास्यति तां रामस्तत्रस्तां तामनिन्दितां दुःखं संचिन्तयन्ती सा बहुशः परिदुर्लभा। प्राणयात्रमकुर्वाणा प्राणान् त्यक्ष्यत् स संशयम् सभूय संशयो जातः सीतायाः प्राणसंक्षये। सत्वं शीघ्रमितो गत्वा सीतां पश्य शुभाननां प्रविश्य नगरीं लङ्कां प्रयच्छ हविरुत्तमम्। एवमुक्तो तवे देवेन्द्रः पुरीं रावणपालिताम् आगच्छन् निद्रया सार्धं भगवान् पाकशासनः। निद्रां चोवाच गच्छ त्वं राक्षसान् सम्प्रमोहय सा ततोक्ता मगवता देवी परमहर्पिता। देवकार्यार्थसिद्ध्यर्थं प्रामोहयत राक्षसान् एतस्मिन्नन्तरे देवः सहस्राक्षः शचीपतिः आस साधवनस्थां तां वचनं छेदमब्रवीत्। देव गजोऽस्मि भद्रं ते इह चास्मि शुचिस्मि ते।